नमस्कारः। अस्याः कथायाः शीर्षकं प्रवचनात् पूर्वम् अभ्यासं कुर्वन्तु। एकदा एका महिला पुत्रेण सह श्रीरामकृष्णपरमहंसगुरुं द्रष्टुम् आगतवती। मम पुत्र अधिकं मधुरं खादति, यत् तस्य आरोग्यस्य कृते हितकरं नास्ति। अतः भवान् कृपया तस्मै उपदेशं ददातु इति सा रामकृष्णपरमहंसगुरुं पृष्टवती। सः किञ्चित् कालं चिन्तितवान्। ततः सप्ताहानन्तरं पुनः आगन्तुम् अवदत्। सा सप्ताहानन्तरं पुत्रेण सह पुनः आगतवती। अधिकं मधुरं खादनं तव स्वास्थ्यं नाशयिष्यति, अतः अधिकं मधुरं मा खाद। इदानीं गुरुः उपदेशं दत्तवान्। अनन्तरं महिलया गुरुः पृष्टः, भोः गुरो, कस्मात् मां सप्ताहानन्तरम् आगन्तुम् आदिशत्? भवान् तदा किमर्थम् उपदेशं न दत्तवान् इति। गुरुः प्रति अवदत्, मम अधिकं मिष्टान्नं भोक्तुं स्वभावः आसीत्, अतः कथम् अहं तम् उपदिशेयम्? अहं सप्ताहं यावत् तं स्वभावं परित्यक्तुम् अभ्यासम् अकरवम्, अतः अधुना अहं तम् उपदिशितुं शक्नोमि। सुभाषितम्। परोपदेशे पाण्डित्यं सर्वेषां सुकरमृणाम्। धर्मं स्वीयमनुष्ठानां कस्यचिन्तु महात्मनः।